ॐ श्री गणेशाय नमः। श्री सरस्वत्यै नमः। श्रीपादवल्लभ नृसिंह सरस्वती श्री गुरुदत्तात्रेयाय नमः। दत्तात्रेयं महात्मानां वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मतृगामि सनोऽवतु वन्दे स्मतृगामि सनोऽवतु। दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामि सनोऽवतु वन्दे स्मतृगामि सनोऽवतु। शरणागतदीनार्तपरित्राणपरायणं नारायणं विभुं वन्दे स्मतृगामि सनोऽवतु वन्दे स्मतृगामि सनोऽवतु। सर्वानर्धहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामि सनोऽवतु वन्दे स्मतृगामि सनोऽवतु। ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनं भक्ताभीष्टप्रदं वन्दे स्मतृगामि सनोऽवतु वन्दे स्मतृगामि सनोऽवतु। शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मतृगामि सनोऽवतु वन्दे स्मतृगामि सनोऽवतु। सर्वरोगप्रशमनं सर्वपीडानिवारणं विपदुद्धरणं वन्दे स्मतृगामि सनोऽवतु वन्दे स्मतृगामि सनोऽवतु। जन्म संसारबन्धघ्नं स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मतृगामि सनोऽवतु वन्दे स्मतृगामि सनोऽवतु। जयलाभयशः काम दातुर्दत्तस्य यस्तवं भोगमोक्षप्रदस्येमं प्रपठेत् दत्तप्रियो भवेत् भोगमोक्षप्रदस्येमं प्रपठेत् दत्तप्रियो भवेत्। दत्तावधूत परमहंस परिव्राजकाचार्य श्री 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 वासुदेवानंद सरस्वती विरचित దత్తస్తవం సంపూర్ణం. ఎవరైతే శ్రీ దత్తస్తవమును పరమ శ్రద్ధా భక్తులతో 40 దినములు పఠిస్తారో వారి యొక్క సంకటములన్నీ కూడా తొలగిపోవును. వారికి శ్రీ దత్త భగవానుని యొక్క కృపచే సర్వ శుభములు కలుగును. ఓం గణేశాయ నమః. ఓం సరస్వత్యై నమః. ఓం శ్రీపాదవల్లభ నృసింహ సరస్వతీ నమః. ఓం శ్రీ గురుదత్తాత్రేయ నమః. ఓం శాంతి శాంతి శాంతి. జీవితంలో అలవికాని కష్టములు చుట్టుముట్టినప్పుడు దత్తావధూత పరమహంస పరివ్రాజకాచార్య శ్రీ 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 వాసుదేవానంద సరస్వతి విరచిత శ్రీ దత్తాత్రేయ ఘోర కష్టోద్ధరణ స్తోత్రము యొక్క పారాయణ శ్రవణము కల్పవృక్షము వలె భక్తులను సదా కాపాడును. దత్తక్షేత్రములన్నింటియందు ఈ పారాయణ విశేష శ్రద్ధా భక్తులతో చేయబడుతుంది. భక్తులందరూ స్వామి అనుగ్రహము పొందెదురుగాక. ఓం శ్రీ గురు దత్తాత్రేయ స్వామినే నమః. శ్రీ దత్తాత్రేయ ఘోర కష్టోద్ధరణ స్తోత్రము. శ్రీపాద శ్రీవల్లభత్వం సదైవ శ్రీ దత్తాస్మాన్ పాహి దేవాదిదేవ భావగ్రాహ్య క్లేశహారిన్ సుకీర్తే ఘోరాత్ కష్టాదుద్ధరాస్మాన్ నమస్తే. త్వం నో మాతా త్వం పితా దిపస్త్వం త్రాతాయోగక్షేమకృత్ సద్గురుస్త్వం త్వం సర్వస్వం నో ప్రభో విశ్వమూర్తే ఘోరాత్ కష్టాదుద్ధరాస్మాన్ నమస్తే. పాపం తాపం వ్యాధిమాదిం చ దైన్యం భీతిం క్లేశం త్వం హరాసు త్వదన్యం త్రాతారం నో వీక్ష్య ఈశాస్తజూర్తే ఘోరాత్ కష్టాదుద్ధరాస్మాన్ నమస్తే. నాణ్యస్త్రాతా నాపి దాతా న భర్తా త్వత్తో దేవత్వం శరణ్యోకహర్తా కుర్వాత్రేయానుగ్రహం పూర్ణరాతే ఘోరాత్ కష్టాదుద్ధరాస్మాన్ నమస్తే. ధర్మే ప్రీతిం సన్మతిం దేవభక్తిం సత్సంగాప్తిం దేహి భుక్తిం చ ముక్తిం భావాసక్తిం చ అఖిలానందమూర్తే ఘోరాత్ కష్టాదుద్ధరాస్మాన్ నమస్తే. శ్లోక పంచకమే తద్యో లోకమంగళవర్ధనం ప్రపటేన్నియతో భక్త్యా స శ్రీదత్తప్రియో భవేత్ ఇతి శ్రీమత్పరమహంస పరివ్రాజకాచార్య శ్రీ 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 వాసుదేవానంద సరస్వతి స్వామి విరచితం ఘోర కష్టోద్ధారణ స్తోత్రం సంపూర్ణం. గురు పాదుకా స్తోత్రం. అనంత సంసార సముద్రతార నౌకాయితాభ్యాం గురుభక్తిదాభ్యాం వైరాగ్య సామ్రాజ్యద పూజనాభ్యాం నమో నమః శ్రీ గురు పాదుకాభ్యాం. కవిత్వవారాసి నిసాగరాభ్యాం దౌర్భాగ్యదావాంబుదమాదికాభ్యాం దూరీకృతానమ్రవిపత్తితాభ్యాం నమో నమః శ్రీ గురుపాదుకాభ్యాం. నతాయయో శ్రీపతితాం సమీయుః కదాచిదప్యాసు దరిద్రవర్యాः మూకశ్రవాచస్పతితాం హితాభ్యాం నమో నమః శ్రీ గురుపాదుకాభ్యాం. నాళీకనీకాసపదాహృతాభ్యాం నానావిమోహాదినివారికాభ్యాం నమజ్జనాభీష్టతతిప్రదాభ్యాం నమో నమః శ్రీ గురుపాదుకాభ్యాం. నృపాళిమౌళి వ్రజరత్నకాంతి సరిద్విరాజజ్జషకన్యకాభ్యాం నృపత్వదాభ్యాం నతలోకపంక్తే నమో నమః శ్రీ గురుపాదుకాభ్యాం. పాపాంధకారార్కపరంపరాభ్యాం తాపత్రయాహేంద్రఖగేశ్వరాభ్యాం జాడ్యాబ్ధిసంశోషణవాడవాభ్యాం నమో నమః శ్రీ గురుపాదుకాభ్యాం. समाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां रमाधवाङ्घ्रिस्थिरभक्तिदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां। स्वार्चापराणाम् अखिलेष्टदाभ्यां स्वाहा सहायाक्षदुरन्दराभ्यां स्वान्ताच्च भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। कामादिसर्पव्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। ॐ श्रीगुरुभ्यो नमः। महामहिमान्वित श्री दत्तात्रेय वज्रकवचम्। ॐ गणेशाय नमः। ॐ सरस्वती देव्यै नमः। श्रीपादवल्लभ श्री नृसिंह सरस्वती श्री गुरु दत्तात्रेय नमः। अस्य श्री दत्तात्रेय वज्रकवचस्तोत्रमन्त्रस्य किरातरूपी महारुद्र ऋषिः अनुष्टुप् छन्दः श्री दत्तात्रेयो देवता द्रां बीजम् आं शक्तिः क्रौं केलकम् ॐ आत्मने नमः। ॐ द्रीं मनसे नमः। ॐ आं द्रीं श्रीं सौः ॐ क्लां क्लीं क्लूं क्लैं क्लौं क्लः। श्री दत्तात्रेय प्रसाद सिद्ध्यर्थे जपे विनियोगः। ॐ द्रां अङ्गुष्ठाभ्यां नमः। ॐ द्रीं तर्जनीभ्यां नमः। ॐ द्रूं मध्यमाभ्यां नमः। ॐ द्रैं अनामिकाभ्यां नमः। ॐ द्रौं कनिष्ठिकाभ्यां नमः। ॐ द्रः करतलकरपुष्टाभ्यां नमः। ॐ द्रां हृदयाय नमः। ॐ द्रीं शिरसे स्वाहा। ॐ द्रूं शिखायै वषट्। ॐ द्रैं श्रों कवचाय हुं। ॐ द्रौं नेत्रत्रयाय औषट्। ॐ द्रः हस्ताय फट्। ॐ भूर्भुवः स्वरोमिति दिग्बन्धः। अथ ध्यानम्। जगदङ्कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्रचन्द्राय परमात्मने कदा योगी कदा भोगी कदा नग्नः पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्तिमुक्तिप्रदायकः वाराणसीपुरस्नायी कोल्हापुरजपादरः माहुरीपुरभिक्षासी सह्यसायी दिगम्बरः इन्द्रनीलसमाकारः चन्द्रकान्तिसमद्युतिः वैडूर्यसदृशस्फूर्तिः चलत्किञ्चिज्जटाधरः स्निग्धदावल्ययुक्ताक्षोऽत्यन्तनीलकनीनिकः भ्रूवक्षः श्मश्रुनीलाङ्कः शशाङ्कसदृशाननः हासनिर्जितनीहारः कण्ठनिर्जितकम्बुकः मांसलांसो दीर्घबाहुः पाणिनिर्जितपल्लवः विशालपीनवश्चाश्च ताम्रपाणिर्दलोदरः मृदुलश्रोणिललितो विशालजगनस्थलः रम्भास्तम्भोपमानोरुजानुपूर्वैकजङ्गकः गूढगुल्पः कूर्मपृष्ठो लसत्। सत्पादोपरिस्थलः रक्तारविन्दसदृशरमणीयपदादरः चर्माम्बरधरो योगी स्मत्सुगामी क्षणे क्षणे ज्ञानोपदेशनिरतो विपद्धरणदीक्षितः सिद्धासनसमासीन ऋजुकायो हसन्मुखः वामहस्तेन वरदो दक्षिणेनाभयङ्करः बालोन्मत्तपिशाचीभिः क्वचिद्युक्तः परीक्षितः त्यागी भोगी महायोगी नित्यानन्दो निरञ्जनः सर्वरूपी सर्वदाता सर्वगः सर्वकामदः भस्मोद्धूलित सर्वाङ्गो महापातकनाशनः भुक्तिप्रदो मुक्तिदाता जीवन्मुक्तो न संशयः एवं ध्यात्वानन्यचित्तो मद्वज्रकवचं पठेत् मामेव पश्यन् सर्वत्र स मया सह सञ्चरेत् दिगम्बरं भस्मसुगन्धलेपनं चक्रं त्रिशूलं डमरुं गदायुधं पद्मासनं योगिमुनीन्द्रवन्दितं दत्तेति नाम स्मरणेन नित्यम्। पञ्चोपचारपूजा। ॐ लं पृथिवीतत्त्वात्मने श्रीदत्तात्रेयाय नमः। गन्धं परिकल्पयामि। ॐ हं आकाशतत्त्वात्मने श्रीदत्तात्रेयाय नमः। पुष्पं परिकल्पयामि। ॐ यं वायुतत्त्वात्मने श्रीदत्तात्रेयाय नमः। धूपं परिकल्पयामि। ॐ रं अग्नितत्त्वात्मने श्रीदत्तात्रेयाय नमः। दीपं परिकल्पयामि। ॐ वं अमृततत्त्वात्मने श्रीदत्तात्रेयाय नमः। अमृतनैवेद्यं परिकल्पयामि। ॐ सं सर्वतत्त्वात्मने श्रीदत्तात्रेय नमः। ताम्बूलादि सर्वोपचारान् परिकल्पयामि। తదనంతరం ఓం ద్రాం అనే మూలమంత్రాన్ని 108 సార్లు జపించాలి. అద వజ్రకవచం. ॐ दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः पालं पात्वानसूये यश्चन्द्रमण्डलमज्जगः कूर्चं मनोमयः पातु हं शं द्विदलपद्मभूः ज्योतिरूपेक्षिणी पातु पातु शब्दात्मकः श्रुति नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः कपोलवत्रिभूः पातु पात्वशेषं ममात्मवित् स्वरात्मा षोडशाराब्जस्थितः स्वात्मावताद्गलम् स्कन्दौ चन्द्रानुजः पातु भुजौ पातु कृतादिभूः जत्रुणी शत्रुजित् पातु पातु वक्षस्थलं हरिः कादिटान्तद्वादसार पद्मगो मरुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितः श्रुतः हठयोगादियोगज्ञः कुक्षीं पातु कृपानिधिः डकारादिपकारान्तदसारसरसीरुहे नाभिस्थले वर्तमानो नाभिं वह्न्यात्मकोऽवतु वह्नितत्त्वमयो योगी रक्षतान्मणिपूरकम् कटिं कटिस्थब्रह्माण्ड वासुदेवात्मकोऽवतु बकारादिलकारान्तषट्पत्राम्बुजबोधकः जलतत्त्वमयो योगी स्वाधिष्ठानं ममावतु सिद्धासनसमासीन ऊरू सिद्धेश्वरोऽवतु वादिशान्तचतुष्पत्र सरोरुह निबोधकः मूलाधारं महीरूपो रक्षताद्वीर्यनिग्रही पृष्ठं च सर्वतः पातु जानुन्यस्तकराम्बुजः जङ्गे पात्ववधूतेन्द्र पात्वङ्घ्रीतीर्थपावनः सर्वाङ्गं पातु सर्वात्मा रोमाण्यवतु केशवः चर्मं चर्माम्बरः पातु रक्तं भक्तिप्रदायकः। प्रियोऽवतु मांसं मांसकरः पातु मज्जां मज्जात्मकोऽवतु अस्तीनि स्थिरदीपायात् वेदां वेदाः प्रपालयेत् शुक्रं सुखकरः पातु चित्तं पातु दृढाकृतिः मनोबुद्धिमहङ्कारं हृषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः बन्धून् बन्धूत्तमः पायच्छत्रुभ्यः पातु शत्रुजित् गृहारामधनक्षेत्रपुत्रादीन् शङ्करोऽवतु भार्यां प्रकृतिवित् पातु पश्वादीन् पातु स्वर्गभृत् प्राणान् पातु प्रदानवज्ञो भक्ष्यादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरो मम प्राच्यां विषहरः पातु पात्वाग्नेयां मखात्मकः यां यां धर्मात्मकः पातु नैर्युत्यां सर्ववैरिहृत् वराहः पातु वारुण्यां वायव्यां प्राणदोऽवतु कौबेर्यां धनदः पातु पात्वैशान्यां महागुरुः ऊर्ध्वं पातु महासिद्धः पात्वदस्ताज्जटाधरः रक्षाहीनं तु यत्स्थानं रक्षत्वादिमुनीश्वरः एतन्मे वज्रकवचं यः पठेत् शृणुयादपि वज्रकाय चिरञ्जीवी दत्तात्रेयोऽहमब्रुवम् त्यागी भोगी महायोगी सुखदुःखविवर्जितः सर्वत्र सिद्धसङ्कल्पो जीवन्मुक्तोऽद्यवर्तते इत्युक्त्वां तद्ददे योगी दत्तात्रेयो दिगम्बरः दलादनूपितजत्वा जीवन्मुक्तः स वर्तते। बिल्लो दूरस्रवा नाम तदानीं श्रुतवानिदं सकृच्छवणमात्रेण वज्राङ्गो भवदप्यसौ इति श्री दत्तात्रेय वज्रकवचं सम्पूर्णम्। सर्वे जना सुखिनो भवन्तु। ॐ शान्ति शान्ति शान्तिः।